धरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये हरनिशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म सम्पृक्तौ वागर्थप्रतिपत्तये जनकपितरं वन्दे पार्वती परमेश्वरं विवेकिनां सर्वेषां सुखदं तीर्थं भारती तीर्थमाश्रये विद्याविनय सम्पन्नं वीतरागं विवेकिनां सर्वेषां सुखदं तीर्थं भारती तीर्थमाश्रये वन्दे वेदान्ततत्त्वज्ञं विधुशेखर भारतीं केयूराणि न भूषयन्ति पुरुषं हारान चन्द्रोज्ज्वला न स्नानं न विलेपनं न कुसुमं